मुखा शिवो नः सुमना भव। विजन्धनुः कपर्दिनो विशल्यो बाणवागम् उता अनेशन्नस्येषव आभुरस्य निषङ्गतिः। या ते तिर्मीडुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। य इषुधिस्तवारे अस्मन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्रा नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय।